स्वाहीत्यनेन मन्त्रेण विष्णुना पूजिता पुरा श्वेतपङ्कजवर्णाम्भा शरचन्द्रनिपाननां चन्दनोक्षिप्त सर्वाङ्गी रत्नभूषणभूषितां रत्नाधारां रत्नगर्भां रत्नागरसमन्वितां भक्तिशुद्धां शराधानां सस्मितां वन्दितां भजे ध्यानेनानेन सा देवी सर्वे च पूजिता भवेत् सर्वे च पूजिता भवेत् स्तवनं विप्रेन्द्रकर्णशाखोक्तमेव जां श्रीनारायणोवाचां जय जय जलाधारे जय श्रीरे जलप्रदे यज्ञसूकरजाये त्वं जयं देहि जयावहे मङ्गले मङ्गलाधारे मङ्गल्ये मङ्गलप्रदे मङ्गलार्थं मङ्गलेशे मङ्गलं देहि मे भवे सर्वाधारे च सर्वज्ञे सर्वशक्तिसमन्विते सर्वकामप्रदे देवी सर्वेष्टं देहि मे भवे पुण्यस्वरूपे पुण्यानां बीजरूपे सनातने पुण्याश्रये पुण्यवदालये पुण्यदे भवे सर्वसस्यालये सर्वसस्याढ्ये सर्वसस्यदे सर्वसस्यहारे सर्वसस्यहरे काले सर्वसस्यात्मये भवे भूमिव सर्वस्वे भूमिपालपरायणे भूमिपानं सुखहरे भूमिं देहि च भूमिदे इदं स्तोत्रं महापुण्यं प्रातरुद्धाय पठेत् कोटिजन्मसु सभवेद बलवान् भूमिवेश्वर भूमिदानकृतं पुण्यं लभ्यते पठनाञ्जने भूमिदानहराल् पापान् मुच्यते नात्र संशय अम्बुवाजी भूकरण पापाल् स मुच्यते ध्रुवम् अन्यकूपे कूपखनन पापाल् स मुच्यते ध्रुवम् परभूमिहराल् पापान् मुच्यते नात्र संशय भूमौ वीर्यत्यागपापाद् भूमौ दीपादिस्थापनाद् पापेन मुच्यते सोऽपि स्तोत्रस्य पठनात्मने अश्वमेधशतं पुण्यं लभते नात्र संशय भूमिदेव्या महास्तोत्रं सर्वकल्याणकारणम् इति श्रीदेवी भागवते नामस्कन्धे नवमोऽध्याय सर्वत्र देवी नाम संकीर्तनम्।